सहनावतु सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै सह वीर्यं करवावहै तेजस्विनावधीतमस्तु तेजस्विनावधीतमस्तु मा विद्विषावहै मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः ॐ भद्रं भद्रं कर्णेभिः शृणुयाम देवाः भद्रं कर्णेभिः शृणुयाम తీసి పెట్టుకో అది ఎక్కడుందో పేజ్ నంబర్ 193 అది ఎందుకు బుక్ పట్టుకున్నావు చేతులు ॐ भद्रं कर्णेभिः शृणुयाम देवाः ॐ भद्रं कर्णेभिः शृणुयाम देवाः ఓం भद्रं కర్ణేభిశ్రయామ దేవాః भद्रं पश्येमाक्षभिर्यजत्राः भद्रं पश्येमाक्षभिर्यजत्राः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः स्थिरैरङ्गैः सुष्ठुवागंसस्तनूभिः स्थिरैरङ्गैः सुष्ठुवागंसस्तनूभिः व्यशेम देवहितं यदायुः व्यसेमदेवहितं यदायुः व्यसेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति नो बृहस्पतिर्ददातु स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः ॐ अथ सूर्याथर्वाङ्गिरसम् ॐ अथ सूर्याथर्वाङ्गिरसम् सूर्या अथर्वाङ्गिरसम् ॐ अथ सूर्याथर्वाङ्गिरसम् व्याख्यास्यामः व्याख्यासामः ब्रह्मा ऋषिः ब्रह्मा ऋषिः गायत्री छन्दः गायत्री छन्दः आदित्यो देवता आदित्यो देवता हंसः सोऽहमग्निनारायण हंससोऽहमग्निनारायण युक्तं बीजं हृल्लेखाशक्तिः हृल्लेखाशक्तिः वियदादिसर्गसंयुक्तं कीलकम्
वियदातिसर्गसंयुक्तं कीलकम् वियदातिसर्गसंयुक्तं कीलकम् चतुर्विध पुरुषार्थसिद्ध्यर्थे चतुर्विधपुरुषार्थसिद्ध्यर्थे विनियोगः विनियोगः षट्स्वरारूढेन षट्स्वरारूढेन बीजेन षडङ्गम् बीजेन षडङ्गम् रक्ताम्बुजसंस्थितम् रक्ताम्बुजसंस्थितम् सप्ताश्वरथिनम् सप्तास्वरधिनम् हिरण्यवर्णम् चतुर्भुजम् पद्मद्वया अभयवरदहस्तम् अभयवरदहस्तम् कालचक्रप्रणेतारम् श्रीसूर्यनारायणम् श्रीसूर्यनारायणम् य एवं वेद स वै ब्राह्मणः स वै ब्राह्मणः ॐ भूर्भुवस्सुवः ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सूर्य आत्मा जगतस्तस्तुषश्च सूर्य आत्मा जगतस्तुषश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते सूर्याद्यज्ञः पर्जन्योन्नमात्मा नमस्ते आदित्य त्वमेव प्रत्यक्षं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि
त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमथर्वासि त्वमेव प्रत्यक्षं मधर्वासि त्वमेव प्रत्यक्षं मधर्वासि त्वमेव सर्वं छन्दोसि त्वमेव सर्वं छन्दोसि त्वमेव सर्वं छन्दोसि आदित्याद्वायुर्जायते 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 आदित्याद्भूमिर्जायते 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 आदित्यादापो जायन्ते आदित्यादापो जायन्ते आदित्यादापो जायन्ते आदित्याद्ज्योतिर्जायते आदित्याज्योतिर्जायते आदित्याज्योतिर्जायते आदित्याद्व्योमदिशो जायन्ते आदित्याद्व्योमदिशो जायन्ते आदित्याद्व्योमदिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद्देवा जायन्ते आदित्याद्देवा जायन्ते आदित्याद्वेदा जायन्ते आदित्याद्वेदा जायन्ते आदित्याद्वेदा जायन्ते आदित्यो वा एष एतन्मण्डलम् आदित्यो वा एष एतत् मण्डलम् आदित्यो वा एष एतन्मण्डलम् तपति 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 असावादित्यो ब्रह्म असावादित्यो ब्रह्मा असावादित्यो ब्रह्मा आदित्योऽन्तःकरण आदित्यो अन्तःकरण आदित्यो अन्तःकरण मनोबुद्धिचित्ताहङ्काराः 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 आदित्यो वै व्यानः समानो दानोपानप्राणः आदित्यो वै व्यानः आदित्यो वै व्यानः समानः आदित्यो वै व्यानः समानः आदित्यो वै व्यानः समानः आदित्यो वै व्यानः समानः उदानोपानः प्राणः उदानोपानः प्राणः उदानो प्राणः प्राणः आदित्यो वै श्रोत्रत्वक् आदित्यो वै स्रोतत्वक् आदित्यो वै स्रोतत्वक् चक्षुरसनघ्राणाः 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 चक्षुरसघ्राणाः चक्षुरसघ्राणाः चक्षुरसनघ्राणाः
चक्षुरसनघ्राणा चक्षुरसनघ्राणा आदित्यो वै वाक्पाणि आदित्यो वै वाणी आदित्यो वै वाक्पाणी पादपायूपस्ताः पादपायुपस्ताः आदित्यो वै शब्दस्पर्श आदित्यो वै शब्दस्पर्श आदित्यो वै शब्दस्पर्श रूपरसगन्धाः रूपरसगन्धाः आदित्यो वै वचनादान आदित्यो वै वचनदानाम् आदित्यो वै वचनदानाम् गमनविसर्गानन्दाः गमनविसर्गानन्दः नवचन ఏమైంది? गमनविसर्गानन्दः आनन्दमयो विज्ञानमयो आनन्दमयो विज्ञानमयो आनन्दमयो विज्ञानमयो विज्ञानघन आदित्यः विज्ञानघन आदित्यः विज्ञानघनादित्यः नमो मित्राय भानवे नमो मित्राय भानवे नमो मित्राय भानवे मृत्योर्मा पाहि मृत्योर्मा पाहि मृत्योर्मा पाहि भ्राजिष्णवे विश्वहेतवे नमः भ्राजिष्णवे विश्वहेतवे नमः भ्राजिष्णवे विश्वहेतवे नमः सूर्याद्भवन्ति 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 भूतानि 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 सूर्येण पालितानि तु सूर्येण पालितानि तु सूर्येण पालितानि तु सूर्येलयम् सूर्येलयं सूर्येलयं प्राप्नुवन्ति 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 यः सूर्यः यः सूर्यः यः सूर्यः सोऽहमेव च सोऽहमेव च सोऽहमेव च चक्षुर्नो देवः चक्षुर्नो देवः चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः सविता चक्षुर्न उत पर्वतः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः चक्षुर्दाता ददातु नः चक्षुर्दाता ददातु नः आदित्याय विद्महे आदित्याय विद्महे आदित्याय विद्महे सहस्रकिरणाय धीमहि सहस्रकिरणाय धीमहि सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात् तन्नः सूर्यः प्रचोदयात् तन्नः सूर्यः प्रचोदयात्